सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवोत्तरात्ताहातु अवदक्षिणात्ताहातु अवचोर्धात्ताहातु अवाधरात्ताहातु सर्वतो मां पाहि पाहि समन्तातु त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वस्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्परिमिता पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तरखण्डाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं भासमङ्कुशधारिणं रदं जवरदं हस्ते विद्वानं मुदिगध्वजं रक्तं लम्बोदरं शूर्पणुकर्णकं रक्तवान् ఒకసారి ఇంకొకసారి ఓకే మహిళా దినోత్సవం అనగానే జోరుగా కట్ చేస్తారు పట్టుకుని సార్ ఇంకొకసారి సార్ ఒకసారి చేయబెట్టండి మేడం ఒకసారి ఓపెన్ చేయండి ఇంకొకసారి ఓకే ఓకే అండి